शुभ सायंकाल। शुभ सायंकाल। वयं सर्वे आज्ञार्थं परस्मैपदः एवं आदेशपदः वयं आज्ञार्थं परस्मैपदः पाठितवन्तः। अद्य इदानीं वयं आज्ञार्थम् आत्मनेपदः पठिष्यामः। तर्हि भवान् जानाति आत्मनेपदः वर्तमानकाले आज्ञार्थस्य परस्मैपदस्य तृतीयां तुताम् अन्तु डैश तंत अभिषेकारूपण आम वयं सर्वे जानीमः। तर्हि आत्मने आज्ञार्थम् आत्मने पदस्य रूपाणि यतोहि भवान् द्रष्टुं शक्नुवन्ति वा? आम्। तर्हि वदतु। ताम् इताम् अन्ताम् स्व इथाम् त्वम् ऐ आवहै आमहै। ताम् इताम् अन्ताम् स्व इथाम् त्वम् ऐ आवहै आमहै। यदा वयं कोऽपि धातुं स्वीकरोति धातुं स्वीकुर्मः वन्दधातु तर्हि किम् अभवत्? वन्दतां वन्देतां वन्दन्तां वन्दस्व वन्देथां वन्दध्वं वन्दै वन्दावहै वन्दामहै। किम् एतत् स्पष्टमस्ति वा न? तर्हि अहम् एकमेकं धातुं ददामि। भवन्तः सर्वे श्रुत्वा वदतु। वन्दधातुः किम् अभवत्? ताम् इताम् अन्ताम् स्व इथां त्वम् ऐ आवहै आमहै। तर्हि पृथ्वी महोदय कृपया वदतु लभ धातुः। लभतां लभेतां लभन्तां लभस्व लभेथां लभध्वं लभै लभावहै लभामहै। भाषतां भाषतां भाषेतां भाषन्तां भाषस्व भाषेथां भाषध्वं भाषै भाषावहै भाषामहै। बहु समीचीनं। भवान् भवति याच धातुः। याचतां याचेतां याचन्तां याचस्व याचेथां याचध्वं याचे याचावहै याचामहै। बहु समीचीनं। कंप धातुः कृपया प्रकल्पं एतत् स्पष्टमस्ति वा न? आम्। तर्हि यदि वयं वन्दधातुः स्वीकुर्मः तर्हि किम् अभवत्? हे अर्चक कृपया वन्दतां। हे अर्चकौ कृपया वन्देतां। हे अर्चकाः कृपया वन्दन्तां। त्वं वन्दस्व युवां वन्देथां यूयं वन्दध्वम्। अहं वन्दै आवां वन्दावहै वयं वन्दामहै। स्पष्टं? स्पष्टं? कृपया एकमेकं वाक्यं वदतु। तर्हि कोऽपि हे भक्तः मन्दिरं गत्वा वन्दतां। हे भक्तौ मन्दिरं गत्वा वन्देतां। हे भक्ताः मन्दिरं गत्वा वन्दन्तां। त्वं वन्दस्व युवां वन्देतां यूयं वन्दध्वं। किम् अहं वन्दे किम् आवां वन्दावहै किं वयं वन्दामहे। भवती कृपया भाषां भवान् कृपया न याचतां। हे याचकौ भवन्तौ कृपया न याचेतां। हे याचकाः भवन्तः कृपया न याचतां। त्वं न याचस्व युवां न याचेतां। यूयं न याचस्व। किम् अहं अहं न याचै आवां न याचावहै वयं न याचामहे। वयं सर्वे जानीमः एकं श्लोकः अस्ति वा?
बहुनी बहु रचयिता ओम सहनावतु सहनौभुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै कहीं आज्ञार्थी दया बहु समीचीनं हे यात्रिक भवान् विमानेन दयतां विमानेन दयतां डी धातु अस्ति दीयतां भवन्तौ विमानेन दयतां हे यात्रिकाः भवन्तः विमानेन दयन्तां बहु समीचीनं त्वं विमानेन दयस्व युवां विमानेन दयेथां यूयं विमानेन दयध्वम् अहं विमानेन दयै आवां विमानेन दयावहै वयं विमानेन दयामः हम विमानेन दयेहि विमानेन दयावहै डी धातु अस्ति दीयावहै कोपी धातु लभ हे बालक भवान् चाकलेह लभतां चाकलेहं लभतां हे बालकौ भवान् भवन्तौ चाकलेहं लभेतां हे बालकाः भवन्तः चाकलेहं लभन्तां त्वं चाकलेहं लभस्व युवां चाकलेहं लभेथां यूयं चाकलेहं लभध्वं किम् अहं चाकलेह लभै किं युवां चाकलेह लभावहै किं यूयं चाकलेह लभामहै अहम् आवां वयम् ओके किम् अहं चाकलेहं लभै किम् आवां चाकलेह लभावहै किं वयं चाकलेहं लभामहै बहु समीचीनं स्पष्टमस्ति आम् कोऽपि समस्या एकं समस्या अस्ति डय धातुः अस्ति डी अस्ति डीयतां डीयताम् अस्ति दीयतामपि शुद्धं दयतामपि शुद्धं उभयमपि शुद्धं दीय अन्य उड़ना उसके अर्थ में डी भी है उड़ना रूपचंद्रिका पुस्तक के अस्ति डी समीचीनं कोऽपि समस्या नास्ति भवान् वक्तुमिच्छति अन्तिमं हे पुत्र भवान् असत्यं न भाषताम् बहु समीचीनं हे पुत्रौ भवन्तौ असत्यं न भाषताम् हे पुत्राः भवन्तः असत्यं न भाषन्ताम् त्वम् असत्यं न भाषस्व युवाम् असत्यं न भाषेताम् यूयम् असत्यं न भाषध्वम् बहु समीचीनं किम् अहम् असत्यं भाषे किम् आवाम् असत्यं भाषामहे किं वयम् असत्यं भाषामहे कृपया एध प्रयोजतु एधः तु वर्धते तर्हि तु अहं समीचीनं धन्यवादः सम्यक् पाठ भवान् सम्यक् पाठितवान् किन्तु केलेन कापि समस्या क्षतिः त्रुटिः दृश्यते थोडो अक्षरद्वयम् यस्मिन् धातौ अस्ति तत्र अन्तिमम् अक्षरं वदनं वन्द कम्प यत्र अक्षरद्वयं भवति तस्मिन् धातौ समीचीनम् एतत् उपस्थापनं कथं करणीयम् उपस्थापनं भवती कृपया आगच्छतु न
सम्यक् उक्तवती हा। प्रायशः अन्यर्थे किं भवति ज्ञातुम् इच्छा तर्हि अवगमनाय सरलता स्यात् तदर्थं प्रयोगं कृत्वा एव पाठनीयम् पूर्वमेव केचन छात्राः वक्तव्यः लघु स्क्रिप्ट् लघु कथा सादृशं संवाद सादृशं करोतु कृपया मां पुस्तकं ददातु और त्वं स्वीकुरु तर्हि अहं वदामि स्वीकरोतु हा। हा तदा किमपि करणीयं द्वितीयं च स्मरणे आगतम् इदानीं प्रायशः उपविशतु वा रूपरटनं